ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम शांति शांति शांति। परम श्रद्धेयाः परम पूज्याः अनवरत स्मरणीयाः प्रभासतीर्थस्य अधिष्ठातारः प्रथम ज्योतिर्लिंगाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः भगवन्तः रसराजप्रभवः भवन्तः सर्वेपि संस्कृतानुरागिणः सद्ग्रन्थं सेवमानाः रसिकाः भावुकाः सज्जनाः स्वजनाश्च भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं चैत्रमासे कृष्णपक्षे अष्टम्यां सोमवासरे एतदनुसारम् एप्रिल मासस्य 21तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां सन्निधिं प्राप्तुम् अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं मङ्गलग्रन्थस्य काचित् यात्रा विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः अत्र अहं ममेति यो भावो देहाक्षादवनात्मनि अध्यासोऽयं निरस्तव्यो विदुषा स्वात्मनिष्ठया। एतस्मिन् पद्ये अहंता भावः ममता भावः इति द्वौ भावौ आत्मज्ञाने बाधकौ स्तः। तयोः भावयोः त्यागपूर्वकं विदुषा किं कर्तव्यं तर्हि अत्र उक्तम् अध्यासोऽयं निरस्तव्यो। निरस्तव्यः अर्थात् अयं भावः दूरः कर्तव्यः। सः भावः अस्ति अहं भावः मम भावः अर्थात् कर्तृत्वविचारः भोक्तृत्वविचारः अर्थात् अध्यासः। अध्यासः अर्थात् मिथ्याज्ञानम्। एतत् सर्वं संत्यज्य विदुषा आत्मनिष्ठया स्थातव्यम् अर्थात् आत्मभावे अस्माकं स्थितिर्भवतु।
केन भवति? शुद्धज्ञानेन भवति। किं शुद्धं ज्ञानं? तर्हि तत्त्वमसि अहं ब्रह्मास्मि इति शुद्धं ज्ञानम्। अलौकिकं ज्ञानं, पारमार्थिकं ज्ञानं, पारलौकिकं ज्ञानम् इति शुद्धं ज्ञानम्, आत्मज्ञानम्। आत्मतत्त्वस्य विचारः एव आत्मज्ञानम्। शरीरे 25 तत्त्वानि सन्ति, किन्तु एकस्यैव तत्त्वस्य सततं चिन्तनम् इति आत्मचिन्तनम्, आत्ममन्थनम्, आत्मविद्या, आत्मज्ञानम् एतदेव परमावश्यकम्। तत्रैव अस्माकं श्रेयः इति भगवत्पादाः निरूपयन्ति। ततश्च अग्रे भगवत्पादाः कथयन्ति, ज्ञात्वा स्वं प्रत्यगात्मानं बुद्धि तद्वृत्तिसाक्षिणं सोऽहमित्येव सद्वृत्त्या नात्मन्यात्ममतिं जहि इति पद्यं वर्तते। अनुष्टुप् छन्दः, आदौ पदच्छेदः। ज्ञात्वा स्वं प्रत्यगात्मानं बुद्धि तद्वृत्तिसाक्षिणम् अहं सः अहम् इति एव सद्वृत्त्या अनात्मनि आत्ममतिं जहि इति पदच्छेदः। श्लोकेऽस्मिन् जहि इति क्रियापदं वर्तते। लोट् लकारस्य मध्यमपुरुष एकवचनस्य इदं क्रियापदम् अस्ति। जहि अर्थात् त्यज। यथा मूढ, धनागम, तर्हि लोकेषणां वित्तेषणां जहि, तद्वदत्र भगवत्पादाः कथयन्ति जहि, त्यज। तर्हि किं त्याज्यमस्ति? तर्हि अत्र उक्तमस्ति अनात्मनि आत्ममतिं जहि। यद् आत्मतत्त्वं नास्ति, तथापि यत्र आत्मतत्त्ववद् एव भावः अस्ति, तं भावं जहि। किन्तु सः भावः कदा त्यक्तुं शक्यते, कदा तस्य त्यागः? तर्हि आदौ उक्तं ज्ञात्वा। अत्र ज्ञात्वा इति त्वान्तरूपं वर्तते। सम्बन्धभूतकृदन्तस्य त्वान्तरूपम् उच्यते ज्ञात्वा। विज्ञाय, बोधं प्राप्य, स्वं प्रत्यगात्मानं, प्रत्यगात्मानं ज्ञात्वा, बुद्धि तद्वृत्ति साक्षिणम्। एका बुद्धिः अस्ति, तस्याः बुद्धेः द्विविधा वृत्ति वर्तते। द्विविधा वृत्ति अर्थात् किं? तर्हि एकः भावः भवति श्रेयसः, एकः भावः भवति प्रेयसः। एका लौकिकी बुद्धि, द्वितीया अलौकिकी बुद्धि। एका बहिर्मुखी बुद्धि, द्वितीया आभ्यन्तरमुखी बुद्धि। एका शरीरस्य विचारपरायणा बुद्धिः, द्वितीया आत्मतत्त्वस्य विचारणे परायणा बुद्धिः। तर्हि अत्र उक्तं वर्तते तदर्थं त्वया सः अहम् इति एव सद्वृत्त्या। एका भवति सद्वृत्तिः, एका भवति दुर्वृत्तिः। बुद्ध्याः वा बुद्धेः द्वे सोपाने स्तः। एकं सोपानमस्ति सद्वृत्तिः, द्वितीयं सोपानमस्ति असद्वृत्तिः। किन्तु तस्याः असद्वृत्तेः त्यागः कथं भवति, निवारणं कथं भवति? तर्हि तदर्थमत्र पुनः उक्तम् अग्रे
सः अहम इति एव सद्वृत्त्या, सोऽहम इति सद्वृत्तिः, कोऽहम इति असद्वृत्तिः। प्रश्नः अस्ति, किन्तु अहम पुरुषः, अहम प्राध्यापकः, अहम पुत्रः, अहम भ्राता, एवं प्रकारेण यदि अस्माभिः स्वपरिचयः दीयते चेत् सा असद्वृत्तिः। किन्तु यदि कश्चित् पृच्छति को भवान्, तर्हि अस्माकम् उत्तरं किं भवति? सोऽहम्, अहं सः अस्मि। एतादृशम् उत्तरम् आगच्छति चेत् किं? सद्वृत्तिः। तर्हि अत्र भगवत्पादाः यथार्थज्ञानेन केवलं पुस्तकादधीतं ज्ञानम् इति न, किन्तु पुस्तकात् गुरुमुखाद् वा ज्ञानं प्राप्य यदा मनुष्यः एकां विशिष्टाम् अवस्थां स्थितिं च यदि प्राप्नोति चेत् तद् ज्ञानं, तद् विलक्षणं ज्ञानम्। अत्र विलक्षणं ज्ञानं नाम किं? सोऽहम् इत्यस्य ज्ञानम्। इति ज्ञात्वा त्वया सांसारिकी बुद्धिः त्याज्या। यथा श्रीमद्भागवते प्रथमस्कन्धे नवमेऽध्याये पितामहः भीष्मः स्वकीयां बुद्धिम् अपि समर्पयति। किन्तु कीदृशीं बुद्धिं समर्पयति, कीदृशीं मतिं समर्पयति? तर्हि तत्र तेन उक्तं वितृष्णां मतिं समर्पयामि इति। मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि। अत्र भगवति इति सप्तमी एकवचनं, परमात्मनि विभौ तादृशी मति आचार्येण देवव्रतेन पितामहेन भीष्मेण सा मति समर्पिता, तादृशी मति समर्पिता, तादृशी नाम वितृष्णा। अत्रापि उक्तं वर्तते यत् केवलं शास्त्राणि पठित्वा न, अपितु तस्यानुभूतिं कृत्वा केवलं बौद्धिकं ज्ञानं न, अपितु आत्मिकं ज्ञानम्, आत्मविषयकं ज्ञानम्, आत्मज्ञानम् इति ज्ञात्वा। परमात्मा कथयति, स्वयं कथयति, भगवद्गीतायां कथयति, 15 अध्याये कथयति, वेदैश्च सर्वैरहमेव वेद्यो। सर्वैः अपि वेदैः अहम् एव वेद्यः। वेद्यः अर्थात् वेत्तुं योग्यः वेद्यः, ज्ञातुं योग्यः ज्ञेयः। तर्हि अहमेव ज्ञेयः अस्मि, अहमेव वेद्यः अस्मि, अन्यत्र त्वया पुरुषार्थः न कर्तव्यः। अतः अत्र उक्तं केवलं पारमार्थिकं ज्ञानम्, आत्मविषयकं ज्ञानं तव श्रेयसे भविष्यति। अतः अत्र उक्तं बुद्धिः साक्षिभावेनापि द्रष्टुं शक्नोति, किन्तु यदि पश्यति चेत्, यदा बुद्धिः साक्षिभावेन पश्यति तदानीं सा बुद्धिः ऋतुम्भरा प्रज्ञा भवति। तस्याः बुद्ध्याः वा तस्याः बुद्धेः नाम भवति ऋतुम्भरा प्रज्ञा। पारमार्थिकम् एव पश्यति, बुद्धिः विचारयति, किन्तु अलौकिकं विचारं करोति चेत् सा पारमार्थिकी बुद्धिः। लौकिक जगतः विचारे परायणा अस्ति चेत् सा लौकिकी बुद्धिः, व्यावहारिकी बुद्धिः, व्यवसायात्मिका बुद्धिः। किन्तु अत्र भगवत्पादाः कथयन्ति न केवलं ग्रन्थस्य ज्ञानम् अपितु अनुभवस्य ज्ञानं महत्वपूर्णम्। एवञ्च प्रत्यगात्मनि आत्ममतिं जहि। एतादृशः भावः यदा शरीरे आत्मभावः भवति, यदा बुद्ध्याम् आत्मभावः भवति,
यदा मनसि आत्मभावः भवति, यदा प्राणेषु आत्मभावः भवति, तदा इमां बुद्धिं जहि इति भगवत्पादाः कथयन्ति। शरीरम् एव आत्मा एतादृशः भावः भवति चेत्तां बुद्धिं जहि। आत्मतत्त्वं भिन्नं, बुद्धितत्त्वं भिन्नं। तर्हि भगवत्पादाः कथयन्ति विचारः इति बुद्ध्याः कार्यं वर्तते। अस्माकं जीवने यदि अस्माभिः विचारः क्रियते चेत् विचारः केन भवति, कया वा भवति, तर्हि बुद्ध्या भवति। विचारपरायणा बुद्धिः भवति। यत्र यत्र बुद्धिः अस्ति तत्र तत्र विचाराः सन्ति। किन्तु कीदृशाः विचाराः कर्तव्याः, एतादृशं पारमार्थिकं ज्ञानं केवलं मनुष्ये अस्ति। मनुष्येषु अपि सर्वेषु नास्ति। भगवच्चिन्तनपरायणाः भवन्ति, शास्त्रचिन्तनपरायणाः भवन्ति। आत्मविषयकं चिन्तनं येषां वर्तते ते एव इदं ज्ञातुम्, इदं विचारयितुं ते प्रवृत्ताः भवन्ति। सर्वेपि न भवन्ति। अतः साक्षिभावेन, उदासीनभावेन, तटस्थभावेन, कूटस्थभावेन यः विचारयितुं शक्नोति सः पारमार्थिकः जनः, सा पारमार्थिकी बुद्धिः। अत्र तस्याः बुद्धेः चर्चा कृता वर्तते। हंसः इति सोऽहम् इत्यस्यैव हंसः। तर्हि अनेनापि इदं ज्ञातुं शक्यते यत् सः कः वा अहं कः इत्यस्य प्रश्नः इति यः प्रश्नः, तस्य प्रश्नस्य उत्तरम् अहं सः। अहं सः। तर्हि अहं सः इति हंसः हंसः इति सोऽहं सोऽहम् इति भावः अत्र भगवत्पादैः निरूपितः वर्तते। अहम् आत्मा, अहम् आत्मा। यदि कश्चित् पृच्छति को भवान्, तर्हि किम् उत्तरम्? अहम् आत्मा। अहम् आत्मा गुडाकेशः। स्वयं भगवान् कथयति भगवद्गीतायाम्, अहम् आत्मा। आत्मा शब्दस्य अर्थः पुनः एकवारम् अस्माभिः स्मर्तव्यः। यच्चाप्नोति यदा दत्ते, यच्चात्ति विषयानिह, यच्चास्य संततो भावः तस्मादात्मेति कीर्त्यते। वायुपुराणे आत्मनः इदं लक्षणं दत्तं वर्तते। तर्हि अयम् आत्मा। शास्त्रस्य परमं चरमं लक्ष्यमस्ति आत्मा। एवं च मानवदेहे एव इदं लक्ष्यं साधयितुं शक्यते। उपनिषत्सु उक्तं वर्तते, प्रणवो धनुःशरो यात्मा ब्रह्म तल्लक्ष्यमुच्यते, अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। उपनिषद्वचनमस्ति। प्रणवो धनुः, प्रणवः नाम ओंकारः, धनुः अर्थात् धनुष्यम्। शरः आत्मा, धनुषी शरसन्धानं कर्तव्यमस्ति, अर्थात् बाणः स्थापनीयः भवति। सः बाणः, सः शरः अस्ति आत्मा। तर्हि प्रणवधनुषा शर आत्मना अस्माकम् अनुसन्धानं किं? लक्ष्यवेदः कुत्र कर्तव्यः? तर्हि उक्तं ब्रह्म तल्लक्ष्यमुच्यते। अस्माकं लक्ष्यमस्ति ब्रह्म। अप्रमत्तेन वेद्धव्यम्। एतद् लक्ष्यं साधयितुं प्रमादः न कर्तव्यः। नान्यथा प्रायः प्रातः जागरणं कृत्वा व्याख्यानश्रवणे प्रमादः भवति। निद्रादेवी बहु पीडयति। किन्तु अत्र उपनिषत्सु
उक्तं वर्तते तत्र प्रमादः न कर्तव्यः। कुत्र प्रमादः न कर्तव्यः? तर्हि प्रणवधनुषि शररूपस्य आत्मनः ब्रह्म इत्यस्य लक्ष्यं वेत्तुं ज्ञातुं प्रमादः न कर्तव्यः। अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। शरः अर्थात् आत्मा, तन्मयः तत्मयः इति तन्मयः, तस्मिन् लयः भवेत्। तस्मिन् कस्मिन्? ब्रह्मणि। ब्रह्मणि अस्माकं लयः भवेत्। तदर्थम् आत्मना इदं सततं चिन्तनीयम्। तर्हि यदि कश्चित् पृच्छति को भवान्, तर्हि अस्माकं समेषामपि एकमेव उत्तरं भवति, समानम् उत्तरं भवति। किम् उत्तरं भवति? अहमात्मा। एतावदेव अस्माभिः वक्तव्यं भवति। अधिकं किमपि उत्तरे न गच्छति, एतदेव आगच्छति, अहमात्मा। तर्हि अयं भावः एव दृढः भवेत्। अहमात्मा इति भावः दृढः कर्तव्यः। अनेन दृढभावेन इदं साधयितुं शक्यते। तर्हि अयम् एकः भावः अस्ति। अयं भावः नाम अहमात्मा इति यः भावः अस्ति तस्य भावस्य विस्तारः कर्तव्यः, व्यापृतिः कर्तव्या। अहमात्मा वर्तमानकाले, अहं पृच्छामि, वर्तमानकाले जगति कः स्वस्य परिचयम् एवं प्रकारेण ददाति? यदि कश्चित् पृच्छति कः भवान्, तर्हि कः एवं प्रकारेण परिचयं ददाति? यदहमात्मा। एवं प्रकारेण कोऽपि परिचयं न ददाति। तर्हि अत्र भगवत्पादाः कथयन्ति एतस्य भावस्य विस्तारः कर्तव्यः, विस्तृतीकरणं कर्तव्यम् एतस्य भावस्य, व्यापकता भवतु। भारतीय परंपरायां यदि परिचयः प्रदातव्यः वर्तते चेत् अनेन प्रकारेण परिचयः दातव्यः। यदि कश्चित् पृच्छति को भवान्, तर्हि अहमात्मा एतदपि वक्तुं शक्यते। भगवत्पादाः एव कथयन्ति चिदानन्दरूपः शिवोऽहं शिवोऽहम्। अयमपि एकः परिचयः अस्माकम्। अहं शिवः, शिवोऽहम्। तृतीयम् उत्तरम् अहं ब्रह्मास्मि। चतुर्थम् उत्तरं तत्त्वमसि। तर्हि एवं प्रकारेण स्वपरिचयं कः ददाति? न कोऽपि ददाति। तर्हि भगवत्पादाः कथयन्ति अनेन प्रकारेण परिचयः दातव्यः इति न, अयं भावः दृढः कर्तव्यः, एतस्य भावस्य विस्तारः कर्तव्यः, व्यापकता भवतु एतस्य भावस्य। तर्हि आत्मनिष्ठो भव। अयं भावः यदि दृढः कर्तव्यः अस्ति चेत् अत्र भगवत्पादाः कथयन्ति आत्मनिष्ठो भव। आत्मनिष्ठो भव इत्यस्य कः अर्थः? सामान्य अर्थः अस्ति इति भवन्तः जानन्ति, सामान्यम् अर्थं भवन्तः जानन्ति। आत्मनिष्ठो भव इत्यस्य आत्मनि निष्ठो भव। अत्र महत्वपूर्णः शब्दः अस्ति निष्ठा। निष्ठा शब्दस्य कः अर्थः भवति? निष्ठा शब्दस्य अर्थः भवति नितरां तिष्ठति इति निष्ठा। झंझावातः आगच्छति, कोलाहलो भवति, प्रलयः भवति, तथापि यः विचलितः न भवति, यस्य भावः यस्मात् स्थानात् विचलितः न भवति, सः निष्ठावान्। व्याकरणे अपि वर्तते तक्तवतु निष्ठा। तत्र तु भिन्नेन अर्थेन अस्ति, किन्तु व्याकरणे अपि एकं सूत्रं वर्तते। अत्रापि उक्तम् आत्मनिष्ठो भव, अर्थात् आत्मनि नितरां तव स्थितिर्भवतु। नितरां तिष्ठति इति निष्ठा। नितरां तिष्ठति, कालक्रमेण तत्र परिवर्तनम् आगच्छति इति न। प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविरता विरमन्ति मध्यः विघ्नैः पुनः पुनरपि प्रतिहन्यमानः प्रारब्धमुत्तमजना न परित्यजन्ति। यथा कथं यत्किमपि भवेत् त्यागः नास्ति एतस्य विचारस्य। अर्थात् एकवारम् अस्माकं श्रद्धा यत्र दृढा भवति,
यत्र स्थिरा भवति तत्र अस्माकं निष्ठा भवतु, सा श्रद्धा नितरां तिष्ठतु, तर्हि सा निष्ठा वर्तते। यदि भावः विचलितः भवति, आन्दोलनं भवति, तरङ्गाः आगच्छन्ति, कदाचित् विचारेषु ऊर्ध्वगतिः भवति, कदाचित् अधोगतिः भवति, तर्हि एवं प्रकारेण न। यथा गुर्जर भाषायाम् एकस्मिन् भजने पानबाई कथयति, मेरु पण डगे पण जेना मन ना डगे न पानबाई। तर्हि अत्रापि पर्वताः यदि विचलिताः भविष्यन्ति चेत् भविष्यन्ति, किन्तु यह एकः आत्मभावः, या एका आत्मनिष्ठा अस्माभिः आरोपिता, सा कदापि विचलिता न भवेत्। तदर्थम् अस्माभिः यत्नः कर्तव्यः, तदर्थं काचित् यात्रा कर्तव्या, तदर्थं पुरुषार्थः कर्तव्यः, तदर्थं प्रयत्नः कर्तव्यः। भगवत्पादाः कथयन्ति, यदि कर्तव्यमस्ति चेत् इदमेकं कार्यं कुरु, अनेन तत् कार्यसिद्धिर्, अनेन तत् साध्यं साधयितुं शक्यते। साध्यं नाम साधयितुं योग्यं साध्यं। यदस्माभिः साधनीयमस्ति, यदस्माभिः प्राप्तव्यमस्ति, तदनेन, अनेन नाम आत्मभावेन, अनया नाम आत्मनिष्ठया। अस्माकं निष्ठा आत्मनि भवतु। संपूर्णोऽपि दिवसः प्रातःकालादारभ्य आरात्रिं यावत् तत्र कदाचित् देहविषयकः अपि विचारः भवति, मनः अपि कुत्रचित् कुत्रचित् धावति, बुद्धिः अपि व्यवसायं करोति, प्राणाः विचरन्ति, स्वकार्यं कुर्वन्ति, किन्तु तत्सर्वं सम्पाद्य यदि एतत् सर्वम् अस्माभिः साक्षिभावेन अवलोक्यते चेत् ज्ञातुं शक्यते, भवतु कुत्रचित् मनः प्रवृत्तं वर्तते, भवतु कुत्रचित् बुद्धिः विचारपरायणा अस्ति, भवतु मया शरीरस्य विचारः कृतः, किन्तु एतत् सर्वमपि यदि अहं साक्षिभावेन पश्यामि चेत् अहम् आत्मनिष्ठः अस्मि, तदेतस्य प्रमाणं वर्तते, तदेतस्य प्रमाणम्। अतः अत्र उक्तम् अहमात्मा, अहं ब्रह्मास्मि, तत्त्वमसि, प्रज्ञानं ब्रह्म, अयमात्मा ब्रह्म। एवं प्रकारेण विचारः कर्तव्यः, एवं प्रकारेण स्वपरिचयः प्रदातव्यः। कदा भवति एतत्? यदा अहम् अहन्तां त्यजामि, ममतां च त्यजामि, तदानीम् एतद् भवितुमर्हति, तावत् न भविष्यति। तर्हि बुद्ध्या यदि विचारः कर्तव्यः अस्ति चेत् अयं विचारः कर्तव्यः। कः विचारः कर्तव्यः? तर्हि लौकिकदृष्ट्या अस्माकं यः परिचयः अस्ति तद् मम वास्तविकं स्वरूपं नास्ति इति विचारः कर्तव्यः। अतः अत्र प्रोक्तं भगवत्पादैः यत् सोऽहमित्येव सद्वृत्त्या, सोऽहम् इति अस्माभिः यदुच्यते अध्यात्मदृष्ट्या विवेकचूडामणौ भगवत्पादाः कथयन्ति सोऽहम् इति सद्वृत्तिः। सावधानेन एतत् श्रोतव्यम्। एका भवति सद्वृत्तिः, द्वितीया भवति असद्वृत्तिः। अत्र भगवत्पादैः उक्तम् एकस्य अहंकारस्य नाशः भवति चेत् पश्चात् सर्वं स्वतः आगच्छति, तदर्थं यत्नः अपि न कर्तव्यः भवति। यदि किमपि बाधकं तत्त्वमस्ति चेत् एकमेव बाधकं तत्त्वमस्ति, तद् बाधकतत्त्वं नाम अहंकारः। अहं वृत्ति, अहं मति, अहंकारः, अहं कृतिः, अहं करोमि इति भावः। भगवद्गीतायां भगवता उक्तं वर्तते अहंकार विमूढात्मा कर्ताहमिति मन्यते। तर्हि तत्र अंतःकरण चतुष्टयमस्ति, तत्र अहंकारस्य चतुर्थं स्थानं वर्तते।
वा तृतीयं स्थानमस्ति मनो बुद्धि अहंकार चित्तानिनाः तत्र श्लोकानुसारम् उच्यते चेत् एवमेव अस्माभिः व्यवहारे किम् उच्यते मन बुद्धि चित्त अहंकार एवं प्रकारेण चतुष्टयं मनः बुद्धिः चित्तम् अहंकारः तर्हि तत्र चतुर्थं स्थानमस्ति किन्तु यदि अस्माभिः सावधानेन साक्षीभावेन स्वमूल्यांकनं स्वावलोकनं क्रियते चेत् ज्ञातुं शक्यते अहंकारस्य चतुर्थं स्थानं नास्ति प्रथमं स्थानं वर्तते कुत्रचिदपि अस्माभिः गम्यते केनचित् अस्माकं व्यवहारः भवति तत्र सर्वादौ अहंकारः आगच्छति अहं कुत्र मया कुत्र स्थातव्यं मम लाभाय किं मम अत्र किं प्रयोजनम् एतस्मिन् विषये एव स्वस्वार्थपरायणः एव अयं विचारयति अयं नाम जीवः अयं जीवः सर्वादौ तदेव विचारयति तर्हि यदि साक्षीभावेन अस्माभिः इदम् अवलोक्यते चेत् ज्ञातुं शक्यते मनः अपि पश्चादागच्छति बुद्धिः अपि पश्चादागच्छति चित्तं तु कुत्रचित् भवति कुत्रचित् न भवति किन्तु अहंकारः प्रप्रथमः भवति सर्वादौ भवति अहं धिया एव एतत् सर्वं विचार्यते तेन कारणेनैव अस्माभिः पारमार्थिकः यः लाभः प्राप्तव्यः वर्तते पारमार्थिका वा पारमार्थिकी या अनुभूतिः कर्तव्या वर्तते सा न भवति आत्मतत्त्वस्य अनुभवः सरलः अस्ति किन्तु अहंकारः तत्र बाधकः वर्तते यदि सः निर्मूलः भवति चेत् बहु सपदि इमाम् अवस्थां प्राप्तुं शक्यते अत्र भगवत्पादैः पुनः एका सद्वृत्तिः अस्ति द्वितीया असद्वृत्तिः वर्तते तदर्थम् एकः शब्दः प्रयुक्तः वर्तते परिच्छिन्नं ज्ञानम् परिच्छिन्नं ज्ञानम् अत्र एकः शब्दः अस्ति परिच्छिन्नं ज्ञानं परिच्छिन्नं ज्ञानं नाम किं परिच्छिन्नं ज्ञानं नाम वृत्तिज्ञानं वृत्तिज्ञानं नाम किं तर्हि सा द्विविधा द्विप्रकारात्मिका सद्वृत्तिः असद्वृत्तिः इति वृत्तिज्ञानम् इदं वृत्तिज्ञानमेव परिच्छिन्नं ज्ञानम् तर्हि सद्वृत्तेः ज्ञानम् असद्वृत्तेः ज्ञानम् इति परिच्छिन्न ज्ञानं वृत्तिज्ञानम् अत्र कुत्रचित् सद्वृत्तिः कुत्रचित् असद्वृत्तिः कुत्रचित् पारमार्थिकी दृष्टिः कुत्रचित् स्वार्थपरायणा वृत्तिः तर्हि अत्र भगवत्पादाः कथयन्ति या पारमार्थिकी बुद्धिः अस्ति या पारमार्थिकी वृत्तिः अस्ति या सद्वृत्तिः अस्ति सा एव सेवनीया सा एव उपासनीया सा तस्याः एव विस्तारः कर्तव्यः तस्याः नाम सद्वृत्तेः एव विस्तारः कर्तव्यः तस्य विकासः कर्तव्यः तस्य व्यापकता भवेत् तादृशः यत्नः कर्तव्यः इति भगवत्पादाः निरूपयन्ति किन्तु मनुष्यस्य दूषणं किम् अस्ति तस्य भावना कुत्र वर्तते तर्हि तस्य भावना कदाचित् शरीरे भवति कदाचित् मनसि भवति कदाचित् बुद्ध्यां भवति कदाचित् प्राणेषु भवति एवं प्रकारेण तर्हि शरीरे बुद्धिः मनसि बुद्धिः बुद्ध्यां बुद्धिः सा असद्वृत्तिः किन्तु आत्मनि बुद्धिः सद्वृत्तिः अत्र सद्वृत्तेः चर्चा कृता तदर्थं किम् अवगन्तव्यं सोऽहम् इति अवगन्तव्यम् इदमेव अस्माभिः वक्तव्यं सोऽहम् सोऽहम् एवं प्रकारेण यदि अस्माभिः श्वासाः स्वीक्रियन्ते चेत् कालक्रमेण अस्माकं कदाचित् बुद्धिः अपि तत्र न भविष्यति किन्तु श्वासानाम् आवागमने सोऽहम् सोऽहम् इति नादः एव अस्माभिः श्रोतुं शक्यते बहूनां महानुभावानाम् अयम् अनुभवः वर्तते किन्तु प्रारम्भदशायां जागृतावस्थायाम् अस्माभिः सावधानेन श्वासाः स्वीकर्तव्याः तस्मिन् समये च सोऽहं सोऽहम् इति भावः कर्तव्यः पश्चादेवमेव यदि वयं कार्यपरायणाः भविष्यामः चेदपि श्वासानाम् आवागमने सोऽहं सोऽहम् इति नादः एव भविष्यति तर्हि इयम् अवस्था उत्तमा अवस्था वर्तते एतस्याः अवस्थायाः
विस्तारः कर्तव्यः। तदर्थं भगवत्पादाः कथयन्ति परिच्छिन्नं ज्ञानम् अर्थात् वृत्तिविषयकं ज्ञानं तत्रापि एका या सद्वृत्तिः अस्ति तत्र अन्वयः कर्तव्यः, या असद्वृत्तिः अस्ति तस्य व्यतिरेकः कर्तव्यः। ताम् असद्वृत्तिं जहि इति अत्र भगवत्पादाः कथयन्ति। असद्वृत्तिं जहि अर्थात् इमाम् अवस्थां जहि। देहाध्यासं त्यज, इंद्रियाध्यासं त्यज, अंतःकरणाध्यासं त्यज, प्राणाध्यासं त्यज इति आचार्य चरणानां श्रीमद् वल्लभाचार्याणां ये पंच अध्यासाः तैः स्वीकृताः सन्ति ते अत्र मिथ्याज्ञानेन निरूपिताः सन्ति। देहे आत्मभावः, इंद्रियेषु आत्मभावः, प्राणेषु आत्मभावः, अंतःकरणे आत्मभावः, तर्हि इमं भावं जहि। तर्हि अत्र भावः न कर्तव्यः अस्ति, अत्रापि भावः न कर्तव्यः अस्ति, तर्हि कुत्र भावः कर्तव्यः? तर्हि आत्मभावं कुरु, आत्मनि भावं कुरु, आत्मभावे स्थिरो भव, आत्मभावे तिष्ठ इति अत्र भगवत्पादानां वचनं वर्तते। अनात्मनि आत्ममतिं जहि। यत्र आत्मतत्त्वं नास्ति तत्र त्वया या आत्मबुद्धिः उत्पादिता वर्तते, निरूपिता वर्तते, स्थापिता वर्तते, तत्र सा बुद्धि दृढ़ा भवेत्। तत्पूर्वं तत् त्यज। इदं मम शरीरम् एव आत्मा अस्ति, अयं विचारः कदाचित् आगच्छति चेदागच्छति, किन्तु सः विचारः दृढः कर्तव्यः नास्ति इति भगवत्पादाः अत्र केन शब्देन निरूपयन्ति? अनात्मनि आत्ममतिं जहि। यद आत्मतत्त्वं नास्ति, यस्य गणना आत्मतत्त्वे न भवति, तत्र आत्मनः गणनां मा कुरु। आत्मनि आत्मभावः भवति, कदाचित् विलम्बेन भविष्यति, चलिष्यति, किन्तु यद आत्मतत्त्वं नास्ति तत्र आत्मतत्त्वस्य भावः दृढः न कर्तव्यः। सः भावः शनैः शनैः अस्माभिः शिथिलः कर्तव्यः वर्तते। नान्यथा सः भावः दृढ़ भविष्यति चेत् पुनर्जन्मनः कारणं स्वयमेव उत्पन्नं भविष्यति। अतः अस्माभिः अत्र इदमेव सावधानेन स्वीकर्तव्यं वर्तते इति अद्य एतदेव कथनस्य तात्पर्यं वर्तते। कालः सञ्जातः इति कृत्वा अयं जनः पुनः द्वाभ्यां श्लोकाभ्याम् अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।